ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानस्यन्नोदिभिः सीदसादनं प्रणो देवी सरस्वती वाजे भ्रुवाजिनीवती धीनामवित्र्यवधु ॐ गुं गुरुभ्यो नमः ऋषिभ्यो नमः ॐ सर्वदेवतेभ्यो नमः ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वद्यमः शन्न इन्द्रो बृहस्पति शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि हृदं वदिष्यामि सत्यं वदिष्यामि तन्माववतु तदु वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति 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 ॐ भद्रं कर्णेभिः शृणुयाम देवः भद्रं पश्येमाक्षभद्रजत्रः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धस्रवः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृदं